गणानां त्वा गणपतिगुं हवामहे कविं कवीनामुपमश्रवस्तमम् ज्येष्ठराजं ब्रह्मणां ब्रह्मणस्पत आनः शृण्वन्नोतिभिः सीद सादनम् प्रणो देवी सरस्वती वाजेभिर्वाजिनीवती धीनामवित्रयवतु गणेशाय नमः। सरस्वत्यै नमः। श्रीगुरुभ्यो नमः। हरिः ॐ। ॐ शान्तिः शान्तिः शान्तिः। हिरण्यवर्णा शुचयः पावकाया सुजातः कश्यपो यास्विन्द्रः अग्निया गर्भं दधिरे विरूपास्तानापश्षड्गस्योना भवन्तो या सागुं राजा वरुणो याति मध्ये सत्यानृते अवपश्यं जनानाम् मधुश्च्युतशुचयो या पावकास्तानापश्षड्गस्योना भवन्तो यासां देवा दिवि कृण्वन्ति भक्ष्यं या अन्तरिक्षे बहुधा भवन्ति या पृथिवीं पयसोन्दन्ति शुक्रास्तामानश्षड्गस्योना भवन्तो शिवेन मा चक्षुषा पश्यदापः शिवया तनुवोपस्पृशदत्वचं मे सर्वागुम् अग्निगुम् रप्सुषदो हुवे वो मयि वर्चो बलमोजो निधत्ता पवमानः सुवर्जनः पवित्रेण विचर्षणिः यः पोता स पुनातु माम् पुनन्तु मा देव जनाः पुनन्तु मनवो धिया पुनन्तु विश्व आयवः जातवेदः पवित्रवद् पवित्रेण पुनाहि माम् शुक्रेण देवदेद्यत अग्ने कृत्वा क्रतुगुम्रणो यत्ते पवित्रमर्चिषि अग्ने विततमन्तरा ब्रह्म तेन पुनीमहे उभाभ्यां देव सवितः पवित्रेण सवेन च इदं ब्रह्म पुनीमहे वैश्वदेवे पुनते देव्यागात् यस्यै भक्वेत्तनुवो वेदपृष्ठाः तया मदन्तः सदमाद्येषु वयग्रस्यामपतयोरयेणाम् वैश्वानरो रश्मिभिर्मा पुनातु वातः प्राणेने शिरोमयो भूः द्यावा पृथिवी पयसा पयोभिः ऋतावरी यज्ञिये मा पुनीताम् बृहद्भिः सवितस्तृभिः वर्षिष्ठैरेव मन्मभिः अग्ने रक्षये पुनाहि मा येन देवा अपुनता येनावो दिव्यङ्गजः तेन दिव्येन ब्रह्मणा इदं ब्रह्म पुनीमहे यः पावमानीरध्येति ऋषिभिः संवृतगुं रसम् सर्वगुं सबोधमश्नाते स्वदिदं मातरिश्वरा पावमानीर्यो अध्येति ऋषिभिः संवृतगुं रसम्। तस्मै सरस्वते दुहे क्षीरगुं सर्पिर्मधूदकम् पावमाने स्वत्यगने सुदुदाहि पयस्वतेः ऋषिभिः संवृतो रसः ब्राह्मणेष्वमृतगुं हितम् पावमानेर्दिशन्तु नः इमं लोकमथो अमुम् कामान् समर्थयन्तु नः देवैर्देवैः सवाभृता पावमाने स्वत्ययने सुदुगाधिघृतश्च्युतः ऋषिभिः संवृतो रथः ब्राह्मणेष्वमृतगुं हितम् येन देवा पवित्रेण आत्मानं पुनते सदा तेन सहस्रधारेण पावमान्यः पुनन्तु मा प्राजापत्यं पवित्रम् ततोद्यामगुं हिरण्मयम् तेन ब्रह्मविदो वयम् भूतं ब्रह्म पुनीमहे इन्द्रः सुनीते सह मा पुनातु सोमः स्वस्त्या वरुणः समीक्ष्या यमो राजा प्रवृणाभिः पुनातु माम् जातवेदा मोर्जयन्त्या पुनातु भूर्भुवः सुवः तच्छय्योरावृणीमहे गातुं यज्ञाय गातुं यज्ञपतये दैवे स्वस्तिरस्तु नः स्वस्तिर्मानुषेभ्यः ऊर्ध्वं जिगातु भेषजम् शन्नो अस्तु द्विपदे शं चतुष्पदे ॐ शान्ति शान्ति शान्तिः। यदक्षरपदभ्रष्टं मात्राहीनं तु यद्भवेत् तत्सर्वं क्षम्यतां देवा नारायण नमोऽस्तु ते। विसर्गबिन्दुमात्राणि पदपादाक्षराणि च न्यूनानि चातिरिक्तानि क्षमस्व साईश्वरा। अपराधसहस्राणि क्रियन्ते हर्निशं मया दासोऽहमिति मामत्वा क्षमस्व साईश्वरा। अन्यथा शरणं नास्ति त्वमेव शरणं मम तस्मात् कारुण्यभावेन रक्ष रक्ष साईश्वरा। हरिः ॐ तत्सत् श्री साईश्वरार्पणमस्तु।